जोरिकानि पवनावान् मधुरानां राम्ना महान्ता मे त्रिपर्वतं व्यातः सृजाद्वारः आवायद्धान् मानान् ओईता आदर्दरोत्थां सृजाः कानि त्वमर्भवान् मधुराणाङ्गाराम्ना महान्तमिन्द्रपर्वतं व्यादाः सृजाद्धाराः अवायदान् मान्तावहान् आवो राजा नामद्वारस्य रुद्रां होता राप्सतेजाः रोदसीयोः अग्निं पोराणै नोरचित्तत् हिरण्यरो पावसाय कानो द्वा तद्वोः वा गाया सुतै सा पुरोहता त्यासा त्वानाय शयते हा ओहाय गा स्वपताय धनपताय नाम
ओम शांति शांति शांति।